स्वपतिभ्यश्च नमो नमः भवाय च रुद्राय च नमः सर्वाय च पशुपते च नमो नीलग्रीवाय च क्षितिकंठाय च नमः सपर्दिने च व्युक्त केशवाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च चिकित्साय च नमो मेधुष्टमाय केशमते च नमो अश्वाय च वामनाय च नमो बृहते च वर्षणीय च नमो भद्राय च सप्रद्धे च नमो अग्रवाय च प्रथमाय च नमः आसवे यादिराय च नमः शीघ्राय च धीमशीभ्याय च नमः ऊर्म्याय च चावस्वन्याय च नमो नादियाय च द्वीप्याय च